భవద్గగనత్వాత్ ఇత్యత్ర సాహితావచ్ఛిన్న సంబంధావచ్ఛిన్న సాహితావచ్ఛిన్నతావచ్ఛిన్న ప్రతియుతాకాభావత్వ సమన్వితాః సాహితావచ్ఛిన్న సంబంధావచ్ఛిన్న సాధ్యనిష్ట ప్రతియుతాకాభావవృత్తిః సాధ్యసామాన్యాయ ప్రతియుతా తాదృశ ప్రతియుతావచ్ఛిన్న సంబంధేన సాధ్యాభావాధికరణత్వం మోక్షణీయం చిత్తం కాలిక సంబంధేన ప్రమేయనాస్తిత్యభావ కాలికేర్నాస్తిత్యభావనిష్ట ప్రతియుత అభావత్వావచ్ఛిన్న ప్రతియుత గృహీత సాధ్యజ్ఞ స్వరూప సంబంధావచ్ఛిన్న భవతి సాహితావచ్ఛిన్న సంబంధావచ్ఛిన్న సాహితావచ్ఛిన్నతావచ్ఛిన్న ప్రతియుతాకాభావత్వం కాలిక సంబంధావచ్ఛిన్న ప్రమేయత్వావచ్ఛిన్న ప్రతియుతాకాభావత్వావచ్ఛిన్న స్వరూప సంబంధావచ్ఛిన్న ప్రతియుతాకాభావత్వం సర్వప్రమేయేషు వర్తతే తాదృశ సాధ్యాభావత్వం వ్యాప్యా భవతి యద్యపి వ్యాపికా న భవతి తాదృశ ప్రతియుత అతః తాదృశ ప్రతియుతామాదాయ అవ్యాప్తిః న సంభూతి చేత్ కథం లక్షణసమన్వయః ఇది ప్రష్టవ్యం సాహితావచ్ఛిన్న సంబంధావచ్ఛిన్న సాహితావచ్ఛిన్నతావచ్ఛిన్న ప్రతియుతాకాభావత్వం వ్యాప్యా సాధ్యాభావవృత్తిః సాధ్యసామాన్యాయ ప్రతియుత చిత్తం కాలికేన ప్రమేయనాస్తిత్యభావ స్వరూపేణాస్తిత్యభావ కాలికేనాస్తి ఇది గ్రాహ్య సాహితావచ్ఛిన్నంభావచ్ఛిన్న ప్రతియుతాకాభావత్వ సమన్విత సా ప్రతియుతా భవత్యేవ వ్యాపికా వ్యాప్యా చ తాదృశ ప్రతియుతావచ్ఛిన్న సంబంధः కాలిక సంబంధో భవతి కాలిక సంబంధేన లక్షణఘటక సాధ్యాభావస్యాధికరణం కాలిక సంబంధావచ్ఛిన్న ప్రమేయత్వావచ్ఛిన్న ప్రతియుతాకాభావత్వావచ్ఛిన్న స్వరూప సంబంధావచ్ఛిన్న ప్రతియుతాకాభావస్య యావత్ ప్రమేయ స్వరూపస్య కాలికేనాధికరణం జన్యపదార్థాః తన్మూలితవృత్తిత్వాభావः గగనత్వే అస్తి లక్షణసమన్వయः ఇత్యుక్తం एतत् समाधानद्वयम् असङ्गतमेव मधुरानासी घटभिन्नं घटत्वत्वात् इत्यस्मिन् स्थले अव्याप्तिमुक्त्वा साध्याभाववृत्ति साध्यामान्ये प्रचुतायाम् अत्यन्ताभावत्वरूप अनियोगितानिरूपितत्वरूपं किञ्चित् विशेषणं दत्तम् तत्तु इदानीम् असङ्गतं भवति घटभिन्नं घटत्वत्वात् इत्यत्र घटत्वत्वं कुत्र वर्तते घटत्वे वर्तते तत्र घटभेदः वर्तते घटत्वं भिन्नं घटात् घटत्वं भिन्नमेव अयं घटभिन्नं घटत्वत्वात् इत्यत्र घटभेदाभावः प्रतियोगिस्वरूपो भवति प्रतियोगितावच्छेदकस्वरूपो भवति घटभेदाभाववृत्तिः इत्युक्तौ घटवृत्तिः साध्यसामान्यया घटभेदीयाया प्रतियोगिता घटनिष्ठा प्रतियोगिता प्रतियोगितावच्छेदकसम्बन्धः तादात्म्यसम्बन्धः तेन सम्बन्धेन लक्षणघटकसाध्याभावाधिकरणं घटभेदत्वावच्छिन्न स्वरूपसम्बन्धावच्छिन्न प्रतियोगिताभावस्य घटत्वस्वरूपस्य तादात्म्येनाधिकरणं घटत्वस्याधिकरणं घटत्वमेव तन्निरूपितवृत्तित्वं घटत्वत्वे वर्तते वृत्तित्वाभावो नास्ति च इति मधुरानाथैः अव्याप्तिः अधीता तादृश अव्याप्ति परिहारार्थं साध्याभाववृत्ति साध्यामान्ये प्रचुतायाम् अत्यन्ताभावत्वरूप अनियोगितानिरूपितत्वं निवेशितम् घटभेदीय प्रचुता घटनिष्ठप्रचुता गृहीता खलु एतादृशप्रचुता अन्योन्याभावत्वरूप अनियोगितानिरूपितप्रचुता भेदत्वरूप अनियोगितानिरूपितप्रचुता न तु अत्यन्ताभावत्वरूप अनियोगितानिरूपितप्रचुता अत्यन्ताभावत्वरूपानियोगितानिरूपितप्रचुता कथं भवति कथं स्वीकार्या इत्युक्तौ घटभिन्नं घटत्वत्वात् घटभेदस्वरूपेण नास्ति इत्यभावः समवायेन नास्ति इति अभावग्राह्यः घटभेदाभावः स च घटभेदस्वरूपः घटभेदस्वरूपेण नास्ति इत्यभावः समवायेन नास्ति इति ग्राह्यम् तादृश घटभेदाभावत्वावच्छिन्न प्रचुता अत्यन्ताभावत्वरूप अनियोगितानिरूपित घटभेदाभावः घटभेदाभावो नास्ति च भावीय प्रचुता घटभेदाभावनिष्ठा अत्यन्ताभावत्वरूप अनियोगितानिरूपिता सा भवति तादृश प्रचुतावच्छिदकसम्बन्धः समवायसम्बन्धो भवति समवायसम्बन्धेन घटभेदाभावस्य घटत्वस्याधिकरणं घटो भवति घटस्वरूपत्वे तस्याधिकरणं कपालं भवति तन्निरूपितवृत्तित्वाभावः घटत्वत्वे अस्ति इति लक्षणसमन्वयः इति उक्तम् अत्यन्ताभावत्वरूपानियोगितानिरूपितत्वं साध्याभाववृत्ति साध्यसामान्येय प्रतियोगिताया निवेश्य
घटभिन्नं घटत्वत्वात् इत्यत्र अव्याप्तिः परिहृता सा इदानीं न संगच्छते प्रकारद्वयानुसारेण उक्तस्थलद्वये अव्याप्तिपरिहारे अस्मिन् स्थले अनुपपन्नं भवति प्रथमस्मिन् कल्पे साधितावच्छेदसम्बन्धावच्छेदविच्छिन्न साध्यनिष्ठ प्रतियोगिता का अभावत्वाविच्छिन्नत्वं साध्याभाववृत्ति साध्यसामान्ये प्रतियोगितायां निवेशितम् अस्मिन् कल्पे घटभिन्नं घटत्वत्वात् इत्यत्र अव्याप्तिः सम्भवति वा न वा इति विचार्यताम् घटभेदीय प्रतियोगिता गृहीता घटनिष्ठ प्रतियोगिता घटनिष्ठ प्रतियोगिता घटत्वावच्छिन्ना भवति न तु साधितावच्छेदसम्बन्धावच्छिन्न साध्यनिष्ठ प्रतियोगिता का अभावत्वाविच्छिन्ना सह च साध्याभाववृत्तिः साधितावच्छेदसम्बन्धावच्छिन्न साध्यनिष्ठ प्रतियोगिता का अभाववृत्तिः साध्यसामान्य साधितावच्छेदसम्बन्धावच्छिन्न साध्यनिष्ठ प्रतियोगिता का अभावत्वाविच्छिन्ना प्रतियोगिता इत्युक्तौ घटभेदीय घटत्वाविच्छिन्न प्रतियोगिता गृहीतुं न शक्यते तादृशप्रतियोगितावच्छेदसम्बन्धस्तादाप्यसम्बन्धः तेन सम्बन्धेन घटभेदाभावस्य घटत्वस्याधिकरणं घटत्वं तद्वृत्तित्वं घटत्वत्वे वर्तते वृत्तित्वाभावो नास्ति इति अव्याप्तिः वक्तुं न शक्यते साधितावच्छेदसम्बन्धावच्छिन्न साध्यनिष्ठ प्रतियोगिता का अभावत्वाविच्छिन्न प्रतियोगिता इत्युक्तौ घटभेदः स्वरूपेण नास्ति इत्यभावः समवायेन नास्ति इत्यभावं गृहीत्वा तादृशाभावत्वाविच्छिन्न प्रतियोगिता ग्राह्या तादृशप्रतियोगितावच्छेदसम्बन्धः समवायसम्बन्धो भवति समवायसम्बन्धेन घटभेदाभावस्य घटत्वस्याधिकरणं घटः तद्वृत्तित्वाभावः घटत्वत्वे वर्तते इति लक्षणसमन्वयो भवति अव्याप्तिरेव न सम्भवति अव्याप्तिविधाय अत्यन्ताभावत्वरूपानियुतानुरूपित्वं विशेषणनिवेशनं व्यर्थं स्यात् द्वितीयकल्पे साधितावच्छेदसम्बन्धावच्छिन्न साधितावच्छेदकावच्छिन्न प्रतियोगिताभावत्व समनीतत्वं साध्याभाववृत्ति साध्यसामान्ये प्रतियोगितायां निवेशितम् तादृशकल्पानुसारणेऽपि अत्र अनुपपत्तिः दुर्वारा घटभिन्नं घटत्वत्वात् इत्यस्मिन् स्थले घटभेदाभावः घटस्वरूपो भवति घटनिष्ठप्रतियोगिता गृहीता साधितावच्छेदसम्बन्धावच्छिन्न साधितावच्छेदकावच्छिन्न प्रतियोगिताभावत्वं कुत्र वर्तते घटभेदत्वावच्छिन्न स्वरूपसम्बन्धावच्छिन्न प्रतियोगिताभावत्वं घटे वर्तते घटत्वे च वर्तते प्रतियोगिता कुत्र वर्तते घटमात्रे वर्तते घटभेदाभावः घटस्वरूपः घटत्वस्वरूपोऽपि इत्युक्तम् घटभेदाभावत्वं कुत्र वर्तते घटे वर्तते घटत्वे च वर्तते घटभेदीय प्रतियोगिता कुत्र वर्तते घटमात्रे वर्तते साध्याभावत्व व्यापिका भवति वा नैव भवति तथा च साधितावच्छेदसम्बन्धावच्छिन्न साधितावच्छेदकावच्छिन्न प्रतियोगिता भावत्व समनीता घटत्वावच्छिन्न प्रतियोगिता न भवति परन्तु घटभेदाभावः समवायेन नास्ति इत्यभावः गृहीतश्चेत् साधितावच्छेदसम्बन्धावच्छिन्न साधितावच्छेदकावच्छिन्न प्रतियोगिता भावत्व समनीता भवति तादृशप्रतियोगितावच्छेदसम्बन्धः समवायसम्बन्धः तेन सम्बन्धेन साध्याभावेन घटत्वाधिकरणं घटः घटस्याधिकरणं कपालं तन्निरूपितवृत्तित्वाभावः घटत्वे अस्ति इति लक्षणसमन्वयो भवति अव्याप्तिरेव न सम्भवति कथम् अव्याप्तिमभिधाय अत्यन्ताभावत्वरूपानियुतानिरूपितत्वविशेषणदानम् अनावश्यकं भवति इति ग्रन्थविरोधः अतः एतत् कल्पद्वयम् अनुसृत्य पूर्वोक्तस्थलद्वये अव्याप्तिपरिहारः न सङ्गच्छते इति दोषः अवशिष्टः घटभिन्नं घटत्वत्वात् इत्यत्र अव्याप्तिं न सम्भवति तादृशं मूलविरोधि कल्पद्वयं न रमणीयम् तथा च पूर्वोक्तस्थलद्वये अव्याप्तिपरिहारः कथम् इति शङ्का अवशिष्यते तादृशशङ्कापरिहारार्थं मूलग्रन्थः एवं यथा उपपद्यते तथा स्थलद्वये अव्याप्तिपरिहारः कर्तव्यः मूलग्रन्थ अनुसारेणैव घटभिन्नं घटत्वत्वादित्यत्र घटभेदाभावो नास्ति इति अचिन्त्याभावो न गृह्यते घटभेदाभावो न घटभेदाभावत्वावच्छिन्न तादात्म्यसम्बन्धावच्छिन्न प्रतियोगिताभावस्य ग्रहणे साध्याभाववृत्तिः घटभेदाभाववृत्तिः साध्यसामान्य घटभेदाभावाभावीय घटभेद
प्रतीतावच्छेदसम्बन्धः तादात्म्यसम्बन्धः तादात्म्येन घटभेदाभावस्य घटत्वस्याधिकरणं घटत्वं तन्निरूपितवर्तित्वं घटत्वत्वे वर्तते वर्तित्वाभावो नास्ति व्याप्तिः इति वक्तुं शक्यते। तादृशाभावः गृहीतुं शक्यते वा इत्युक्तौ घटभेदाभावत्वावच्छिन्न तादात्म्यसम्बन्धावच्छिन्न प्रतीताभावः घटत्वे नास्ति, घटभेदस्वरूपः न भवति। घटभेदस्तु घटत्वे वर्तते। घटभेदाभावाभावः घटभेदस्वरूपः इति वक्तव्यम्। घटभेदाभावत्वावच्छिन्न तादात्म्यसम्बन्धावच्छिन्न प्रतीताभावं गृहीत्वा घटभिन्नं घटत्वत्वाच्यत्र अव्याप्तिः तत्र सम्पादयितुं शक्यते इति तु न भ्रमितव्यम्। घटभेदाभावत्वावच्छिन्न तादात्म्यसम्बन्धावच्छिन्न प्रतीताभावः घटभेदाभावो न इति भेदः घटत्वेन सम्भवति। घटभेदस्तु घटत्वे वर्तते। घटभेदः घटत्वे वर्तते। घटभेदाभावो न इति भेदस्तु घटत्वेन सम्भवति। तथा च घटभेदाभावत्वावच्छिन्न तादात्म्यसम्बन्धावच्छिन्न प्रतीताभावः साध्यस्वरूपः न भवति इति कृत्वा घटभेदस्वरूपो न भवति इति तादृशाभावम् उपादाय तत्प्रतीतावच्छेद तादात्म्यसम्बन्धेन घटत्वाधिकरणं घटत्वं तद्वर्तित्वं घटत्वत्वे वर्तते वर्तित्वाभावो नास्ति इति तत्र अव्याप्तिः वक्तुं न शक्यते। अव्याप्तिपरिहारार्थम् अत्यन्ताभावत्वं निरूपितत्वं प्रतीतायान्निवेशनीयमिति समर्थयितुं न शक्यते। तथा च कल्पद्वयानुसारेण अव्याप्तिपरिहारः नैव युक्तः। तथा चेत् इदानीं कालिकेन प्रमेयं नास्ति, घटभेदो नास्ति। घटानीकस्वरूपसम्बन्धेन घटभेदाभावत्वं कुत्र वर्तते? घटभेदाभावत्वं घटे वर्तते, घटत्वे वर्तते। घटानीकस्वरूपसम्बन्धेन घटभेदाभावत्वं कुत्र वर्तते? घटे वर्तते। घटभेदाभावत्वं घटे वर्तते, घटत्वे वर्तते। घटानीकस्वरूपसम्बन्धेन घटभेदाभावत्वं कुत्र वर्तते? घटे वर्तते। घटभिन्नं घटत्वत्वात् इत्यत्र अव्याप्तिः यथा भवति तथा प्रतिपाद्यते। घटभेदाभावो न इति भेदग्रहणे साध्याभावत्वावच्छिन्न प्रतीतावच्छेदसम्बन्धः तादात्म्यसम्बन्धो भवति। तादात्म्यसम्बन्धेन घटभेदाभावस्य घटत्वस्याधिकरणं घटत्वं तद्वर्तित्वमेव घटत्वत्वे वर्तते, अतः अव्याप्तिः इति। तत्र घटभेदाभावो न इति भेदः घटभेदाभावो न इति भेदः घटत्वे न याति। घटभेदः कुत्र वर्तते? घटत्वे वर्तते। अतः घटभेदाभावत्वावच्छिन्न तादात्म्यसम्बन्धावच्छिन्न प्रतीताभेदः घटभेदस्वरूपो न भवति। घटभेदः घटत्वे वर्तते, घटभेदाभावो न इति भेदस्तु घटत्वे न याति। अतः एतादृशाभावः न ग्राह्यः। गृहीतश्चेत् घटभिन्नं घटत्वत्वाच्यत्र अव्याप्तिः लगति इति चेत् तत्र उच्यते घटान्यूकस्वरूपसम्बन्धेन घटभेदाभावत्वविशिष्टं न इति भेदः दृश्यते। घटान्यूकस्वरूपसम्बन्धेन घटभेदाभावत्वविशिष्टं न इति भेदः घटे न याति। घटे न याति। घटभेदाभावो न इति भेदः घटत्वेन सम्भवति। घटभेदस्तु घटत्वे सम्भवति इत्युक्तं पूर्वम्। घटानीकस्वरूपसम्बन्धेन घटभेदाभावत्वविशिष्टं न इति भेदः घटत्वे सम्भवत्येव। घटभेदः घटत्वे वर्तते, घटभेदाभावो न इति भेदः घटत्वे न याति। अतः घटभेदाभावो न इति भेदः घटभेदस्वरूपो न भवति इत्युक्तम्। इदानीम् उभयोरैक्यं सम्पाद्यते। घटानियोगस्वरूपेण घटभेदाभावत्वविशिष्टं न इति भेदः कुत्र भवति? स च घटभेदस्वरूप एव घटत्वे भवति। घटानियोगस्वरूपसम्बन्धेन घटभेदाभावत्वविशिष्टं न इति भेदः घटभेदस्वरूप एव। स च घटत्वे सम्भवति।
एतादृशाभावः दृश्यते तादृश भेदीयप्रतियोगितावच्छेदकसम्बन्धः तादात्म्यसम्बन्धः भवति घटानियोगस्वरूपसम्बन्धावच्छिन्न घटभेदाभावत्वनिष्ठ अवच्छेदकता तादात्म्यसम्बन्धावच्छिन्न प्रतियोगिता का भावः घटभेदाभावो न इति भेदेवर्धात् तत्प्रतियोगितावच्छेदकसम्बन्धः तादात्म्यसम्बन्धः तादात्म्यसम्बन्धेन घटभेदाभावस्य घटत्वस्याधिकरणं घटत्वं तन्निरूपितवृत्तित्वं घटत्वे वर्तते वृत्तित्वाभावो नास्ति चव्याप्तिः इति इत्यत्र तात्पर्यम् अतः अत्यन्ताभावत्वरूपानुरूपितत्वं प्रतियोगितायां निवेशितम् इत्युक्तम् तत्र उच्यते कालिकेन प्रमेयेन नास्ति इति भावस्य स्वरूपेण साध्यतायां गगनत्वहेतौ अव्याप्तिः कालिकेन प्रमेयेन नास्ति इत्यभावः कालिकेन नास्ति इत्यभावानियोगस्वरूपसम्बन्धेन कालिकेन प्रमेयेन नास्ति इत्यभावस्वरूपेण नास्ति इत्यभावत्वविशिष्टस्य स्वरूपेणाभावः दृश्यते कालिकेन प्रमेयेन नास्ति इत्यभावः कालिकेन नास्ति इत्यभावानियोगस्वरूपसम्बन्धेन कालिकेन प्रमेयेन नास्ति इत्यभावः स्वरूपेण नास्ति इत्यभावत्वविशिष्टस्य स्वरूपेणाभावः दृश्यते स साध्यस्वरूपः उभयत्र स्वरूपसम्बन्धे प्रतियोगितावच्छेदसम्बन्धो भवति तथा च कालिकेन प्रमेयेन नास्ति इत्यभावः कालिकेन नास्ति इत्यभावानियोगस्वरूपसम्बन्धावच्छिन्न कालिकेन प्रमेयेन नास्ति इत्यभावः स्वरूपेण नास्ति इत्यभावत्वनिष्ठ अवच्छेदकता का स्वरूपसम्बन्धावच्छिन्न प्रतियोगिता का भावः सः एवञ्च साध्याभावस्य साध्यसामान्येय प्रतियोगितावच्छेदसम्बन्धः स्वरूपसम्बन्धो जातः साध्याभावच्छेदसम्बन्धावच्छिन्न साध्यनिष्ठ प्रतियोगिता का भाववृत्तिः प्रतियोगिता इत्युक्तौ प्रथमकल्पानुसारेण तादृश प्रतियोगितावच्छेदसम्बन्धः स्वरूपसम्बन्धो भवति स्वरूपसम्बन्धश्चेत् तादृशस्वरूपसम्बन्धेन लक्षणघटकसाध्याभावः कालिकेन प्रमेयेन नास्ति इत्यभावः स्वरूपेण नास्ति इत्यभावस्य प्रमेयसामान्यभावस्य स्वरूपेणाधिकरणं गगनं भवति तद्वर्तित्वं गगनत्वे वर्तते वृत्तित्वाभावो नास्ति इत्यव्याप्तिः अतः साध्याभावत्वनिष्ठावच्छेदतायां शुद्धस्वरूपसम्बन्धावच्छिन्नत्वं निवेशनीयम् कालिकेन प्रमेयेन नास्ति इत्यभावः कालिकेन नास्ति इत्यभावानियोगस्वरूपसम्बन्धावच्छिन्न कालिकसम्बन्धावच्छिन्न प्रमेयत्वावच्छिन्न प्रतियोगिता का भावत्वावच्छिन्न स्वरूपसम्बन्धावच्छिन्न प्रतियोगिता का भावत्वनिष्ठ अवच्छेदता का स्वरूपसम्बन्धावच्छिन्न प्रतियोगिता का भावः पूर्वं गृहीतः तथा न गृहीतुं शक्यते शुद्धस्वरूपसम्बन्धावच्छिन्नत्वं कालिकेन प्रमेयेन नास्ति इत्यभावः कालिकेन नास्ति इत्यभावः स्वरूपेण नास्ति इति शुद्धस्वरूपसम्बन्धावच्छिन्न प्रतियोगिता का भावो नैव गृहीतः शुद्धस्वरूपसम्बन्धावच्छिन्न प्रतियोगिता का भावश्चेत् कालिकेन साहितावच्छेदसम्बन्धावच्छिन्न प्रतियोगिता का भावत्वनिष्ठ कालिकेन प्रमेयेन नास्ति इत्यभावः स्वरूपेण नास्ति इत्यभावः कालिकेन नास्ति इत्यभावः एव ग्राह्यः भवति साहितावच्छेदसम्बन्धः साध्याभावत्वनिष्ठ शुद्धस्वरूपसम्बन्धावच्छिन्नावच्छेदाक प्रतियोगिता का भावः तादृशभाव प्रतियोगितावच्छेदसम्बन्धः अन्ते विद्यमान प्रतियोगितावच्छेदसम्बन्धः कालिकसम्बन्धो भवति तेन सम्बन्धेन लक्षणघटकसाध्याभावस्य कालिकेन प्रमेयेन नास्ति इत्यभावः स्वरूपेण नास्ति इत्यभावस्याधिकरणं जनिपदार्थः तन्निरूपितवृत्तित्वाभावः गगनत्वे अस्ति इति लक्षणसमन्वयः भवति एवं चेत् घटभिन्नं घटत्वादित्यत्र घटानियोगस्वरूपेण घटभेदाभावत्वनिष्ठस्वरूपसम्बन्ध घटानियोगस्वरूपसम्बन्धावच्छिन्न घटानियोगस्वरूपसम्बन्धावच्छिन्नाया घटभेदाभावत्वनिष्ठावच्छेदता तादृशावच्छेदकता तादात्म्यसम्बन्धावच्छिन्न प्रतियोगिता का भावः गृहीतुं न शक्यते शुद्धस्वरूपसम्बन्धावच्छिन्न साध्याभावत्वनिष्ठावच्छेदता न भवति घटानियोगस्वरूपसम्बन्धावच्छिन्न भवति तथा च एतादृशभावः परन्तु घटभेदाभावत्वनिष्ठ शुद्धस्वरूपसम्बन्धावच्छिन्नावच्छेदता तादात्म्यसम्बन्धावच्छिन्न प्रतियोगिता का भावो ग्राह्यः घटभेदाभावो न इति भेदः घटत्वे नास्ति घटभेदत्व घटत्वे वर्तते अतः घटभेदस्वरूपो न भवति अतः तादात्म्यसम्बन्धं साध्याभाव उपादाय घटभिन्नं घटत्वत्वादित्यत्र अव्याप्तिमुक्त्वा तद्वारणार्थं साध्याभाववृत्ति साध्यसामान्ये प्रतियोगितायाम् अत्यन्ताभावत्वरूपानियोगितानिरूपितत्वं निवेशयितुं न शक्यते इति तादृशग्रन्थविरोधः तदवस्थ एव इति अत्र परमसिद्धान्तः उच्यते साध्यतावच्छेदकसम्बन्धावच्छिन्न साहितावच्छेदकावच्छिन्न प्रतियोगिता का भावत्व व्याप्य
सायुधावच्छेदिक अतिरिक्त संबंधावच्छिन्न प्रतियोगिता का भावत्व अनवच्छिन्ना साध्याभाववृत्तिः साध्यसामान्य या प्रतियोगिता तदवच्छेदिक संबंधेन साध्याभावादिगणत्वं रक्षणीयम् इति प्रसिद्धस्थले लक्षणसमन्वयः कर्तव्यः पर्वतोबन्धमादिचित्र सायुधावच्छेदिक संबंधावच्छिन्न सायुधावच्छेदिकावच्छिन्न प्रतियोगिता का भावत्व व्याप्य सायुधावच्छेदिक अतिरिक्त संबंधावच्छिन्न प्रतियोगिता का भावत्व अनवच्छिन्न साध्याभाववृत्तिः साध्यसामान्य या प्रतियोगिता सायुधावच्छेदिक संबंध संयोग संबंधः सायुधावच्छेदिक धर्मः वन्धित्वम् संयोग संबंधावच्छिन्न वन्धित्वावच्छिन्न प्रतियोगिता का भावत्व व्याप्य संयोगेन वन्धिन्नास्ति च भाव स्वरूपेण नास्ति च भाव उपादाय वन्यभावाभावीय वन्यभावनिष्ठ प्रतियोगितावच्छेदिक संबंध स्वरूप संबंधः तेन संबंधेन साध्याभावादिगणत्वम् अस्मिन् स्थले ग्राह्यम् सायुधावच्छेदिक संबंधावच्छिन्न सायुधावच्छेदिकावच्छिन्न प्रतियोगिता का भावः संयोग संबंधावच्छिन्न वन्धित्वावच्छिन्न प्रतियोगिता का भावः तादृशाभावत्व व्याप्य साध्यावच्छेदिक संबंधावच्छिन्न प्रतियोगिता का सायुधावच्छेदिक अतिरिक्त संबंधावच्छिन्न प्रतियोगिता का भावत्व अनवच्छिन्न संयोग संबंधावच्छिन्न वन्धित्वावच्छिन्न प्रतियोगिता का भावनिष्ठ प्रतियोगिता सायुधावच्छेदिक अतिरिक्त संबंधावच्छिन्न प्रतियोगिता का भावत्व अनवच्छिन्न भवति वन्यभावनिष्ठ प्रतियोगिता तादृश प्रतियोगितावच्छेदिक संबंध स्वरूप संबंधः तेन संबंधेन संयोगेन वन्यभावस्य अधिकरणं हृदादिः तदुवर्तित्वं भूमिस्ति लक्षणसमन्वयः एवं चेत् कालिकेन प्रमेयं नास्ति च भावस्य कालिकेन साध्यतायां न्यन्यत्वरूपहेतौ दोषः परिहर्तव्यः तत्र प्रमेयत्वावच्छिन्न प्रतियोगिता गृहीता कालिकेन प्रमेयं नास्ति च भावः कालिकेन साध्यः जन्यत्वं हेतुः कालिकेन प्रमेयाभावीय प्रतियोगिता प्रमेय सामान्य वर्तते तत्र कालिकेन प्रमेयं नास्ति च भावः कालिकेन नास्ति च भाव एव दृश्यते स च अतिरिक्तः अतिरिक्तोऽपि प्रमेय सामान्यान्तर्गतः इत्युक्तम् सायुधावच्छेदिक संबंधावच्छिन्न सायुधावच्छेदिकावच्छिन्न प्रतियोगिता का भावत्व व्याप्य इत्युक्तौ कालिक संबंधावच्छिन्न प्रमेयाभावत्वावच्छिन्न प्रतियोगिता का भावत्व व्याप्य प्रमेयत्वावच्छिन्न प्रतियोगिता न भवति व्यापिका भवति सायुधावच्छेदिक अतिरिक्त सायुधावच्छेदिक संबंधातिरिक्त संबंधावच्छिन्न सायुधावच्छेदिक अतिरिक्त संबंधावच्छिन्न प्रतियोगिता का भावत्व अनवच्छिन्न भवति कालिकेन प्रमेयं नास्ति च भावः कालिकेन नास्ति च भाव एव गृहीतः अत्र सायुधावच्छेदिक संबंधः कालिक संबंधः एव कालिक संबंधावच्छिन्न प्रतियोगिता का भावत्वावच्छिन्न एव सायुधावच्छेदिक अतिरिक्त संबंधावच्छिन्न प्रतियोगिता का भावत्व अनवच्छिन्न भवति एतादृश प्रतियोगिता कालिकेन प्रमेयं नास्ति च भावः कालिकेन नास्ति च भावनिष्ठ प्रतियोगिता तथापि सायुधावच्छेदिक संबंधावच्छिन्न सायुधावच्छेदिकावच्छिन्न प्रतियोगिता का भावत्व व्याप्य प्रमेयनिष्ठ प्रतियोगिता गृहीता प्रमेयनिष्ठ प्रतियोगिता प्रमेयत्वावच्छिन्न एव सायुधावच्छेदिक अतिरिक्त संबंधावच्छिन्न प्रतियोगिता का भावत्व अनवच्छिन्न प्रमेयनिष्ठ प्रतियोगिता प्रमेयत्वावच्छिन्न तथापि सायुधावच्छेदिक संबंधावच्छिन्न सायुधावच्छेदिकावच्छिन्न प्रतियोगिता का भावत्व व्याप्य न भवति व्यापिका भवति कालिक संबंधावच्छिन्न प्रमेयत्वावच्छिन्न प्रतियोगिता का अभावत्वावच्छिन्न कालिक संबंधावच्छिन्न प्रतियोगिता का अभावत्वम् अतिरिक्ताभावे वर्तते प्रमेयाभावीय प्रतियोगिता यावत् प्रमेयेषु वर्तते व्याप्य न भवति अतः कथं द्राक्ष्या कालिकेन प्रमेयं नास्ति च भावः कालिकेन नास्ति च भावः स्वरूपेण नास्ति एतादृश अभावत्वावच्छिन्न प्रतियोगिता सायुधावच्छेदिक संबंधावच्छिन्न सायुधावच्छेदिकावच्छिन्न प्रतियोगिता का अभावत्व व्याप्य सायुधावच्छेदिक अतिरिक्त संबंधावच्छिन्न प्रतियोगिता का अभावत्व अनवच्छिन्न तादृश प्रतियोगितावच्छेदिक संबंध स्वरूप संबंधः स्वरूप संबंधेन लक्षण घटकस्य साध्याभावस्य अधिकरणम् नित्यपदार्थः तन्निरूपितवर्तित्वाभावः जन्यत्वेऽस्ति लक्षणसमन्वयो भवति इति कालिकेन प्रमेयं नास्ति च भावस्य स्वरूपेण साध्यतायां गगनत्वहेतुः कथं लक्षणसमन्वयः इति आशङ्कायां तत्र कालिकेन प्रमेयं नास्ति च भावः स्वरूपेण नास्ति च भावः कालिकेन नास्ति च भावः तत्र गृहीतः किं
आत्मावच्छिन्न प्रतियोगिता तत्र गृहीता कालिकेन प्रमेयेन नास्ति च भावः स्वरूपेण नास्ति च भावत्वावच्छिन्न प्रतियोगिता गृहीता साहितावच्छिन्न आवच्छिन्न साहितावच्छिन्न संबंधावच्छिन्न प्रतियोगिता का अभावत्वं व्याप्य भवति कालिकेन प्रमेयेन नास्ति च भावः कालिकेन नास्ति च भावः स्वरूपेण नास्ति इति गृहीतम् साहितावच्छिन्न संबंधावच्छिन्न साहितावच्छिन्न प्रतियोगिता का अभावत्वं व्याप्य भवति तत्र भ्रमो भवति वक्तॄणां श्रोतॄणां च कालिकेन प्रमेयेन नास्ति च भावः कालिकेन नास्ति च भावः स्वरूपेण नास्ति च भावः गृहीतः साहितावच्छिन्न संबंधावच्छिन्न प्रतियोगिता का अभावत्वावच्छिन्नैव साहितावच्छिन्न अतिरिक्त संबंधावच्छिन्न प्रतियोगिता का अभावत्व अनवच्छिन्ना भवति प्रतियोगिता कालिकेन प्रमेयेन नास्ति च भावः कालिकेन नास्ति च भावत्वावच्छिन्ना प्रतियोगिता तथापि अतिरिक्ताभावनिष्ठ प्रतियोगिता साहितावच्छिन्न संबंधावच्छिन्न प्रतियोगिता का अभावत्व व्याप्य भवति साहितावच्छिन्न संबंधावच्छिन्न प्रतियोगिता का अभावत्व अवच्छिन्न भवति कालिक संबंधावच्छिन्न प्रमेयत्वावच्छिन्न प्रतियोगिता का अभावत्वावच्छिन्न कालिक संबंधावच्छिन्न प्रतियोगिता का अभावत्वावच्छिन्न खलु प्रतियोगिता गृहीता साहितावच्छिन्न संबंध स्वरूप संबंधातिरिक्त संबंधः कालिक संबंधावच्छिन्न प्रतियोगिता का अभावत्वावच्छिन्न जाता अतः साहितावच्छिन्न संबंधातिरिक्त संबंधावच्छिन्न प्रतियोगिता का अभावत्वावच्छिन्न अनवच्छिन्ना न भवति साहितावच्छिन्न संबंधावच्छिन्न प्रतियोगिता का अभावत्वं सर्वप्रमेयेषु वर्तते कालिक संबंधावच्छिन्न प्रमेयत्वावच्छिन्न प्रतियोगिता का अभावत्वावच्छिन्न कालिक संबंधावच्छिन्न प्रतियोगिता का अभावत्वं अतिरिक्त अभाव मात्रे वर्तते न साध्याभावत्वं व्याप्य भवति साहितावच्छिन्न अतिरिक्त संबंधावच्छिन्न प्रतियोगिता का अभावत्व अनवच्छिन्ना न भवति इति एषा प्रतियोगिता नग्राक्ष्या एवं गृहीत्वा कालिक संबंधिनि प्रमेयवान् गगनत्वाच्चत्र अव्याप्तिः वक्तुं न शक्यते परन्तु कथं ग्राह्यम् कालिकेन प्रमेयेन नास्ति च भावः स्वरूपेण नास्ति च भावः कालिकेन नास्ति इति ग्राह्यः कालिक संबंधावच्छिन्न प्रमेयत्वावच्छिन्न प्रतियोगिता का अभावत्वावच्छिन्न स्वरूप संबंधावच्छिन्न प्रतियोगिता साहितावच्छिन्न अतिरिक्त संबंधावच्छिन्न प्रतियोगिता का अभावत्व अनवच्छिन्ना भवति साहितावच्छिन्न संबंधावच्छिन्न प्रतियोगिता का अभावत्व व्याप्याति भवति तादृश प्रतियोगितावच्छिन्न संबंधः कालिक संबंधो भवति कालिकेन लक्षणघटकस्य कालिक संबंधावच्छिन्न प्रमेयत्वावच्छिन्न प्रतियोगिता का अभावत्वावच्छिन्न स्वरूप संबंधावच्छिन्न प्रतियोगिता का अभावस्य कालिकेनाधीरणं जन्यपदार्थाः तन्निरूपितवर्तित्वाभावः गगनत्वेस्थिति लक्षणसमन्वयः घटभिन्नं घटत्वादित्यत्र मूले कथम् अव्याप्तिः लगति तत्परिहारार्थम् अत्यन्ताभावत्रूप अनियुक्तानिरूपित विशेषणस्य सार्धक्यं च कथं भवति इति तु विवेचनीयम् तत्र घटभेदीय प्रतियोगिता घटे वर्तते घटभेदाभावः घटस्वरूपो भवति घटत्वस्वरूपवतो घटस्वरूपो भवति तद्वृत्ति प्रतियोगितावच्छेद सम्बन्धः तादात्म्य सम्बन्धः तेन घटभेदाभावस्य घटत्वस्याधिकरणं घटत्वं तद्वृत्तित्वं घटत्वत्वे वर्तते इत्यव्याप्तिरभेता इदानीं घटनिष्ठ प्रतियोगिता गृहीता साधितावच्छेद संबंधावच्छिन्न साहितावच्छेदावच्छिन्न प्रतियोगिता का अभावत्वं कुत्र वर्तते घटभेदत्वावच्छिन्न स्वरूप संबंधावच्छिन्न प्रतियोगिता का अभावत्वं घटभेदाभावत्वं घटे वर्तते घटत्वे इति वर्तते साहितावच्छेद संबंधावच्छिन्न साहितावच्छेदावच्छिन्न प्रतियोगिता का अभावत्वं व्याप्य भवति घटनिष्ठ प्रतियोगिता व्याप्य भवति साहितावच्छेद अतिरिक्त संबंधावच्छिन्न प्रतियोगिता का अभावत्व अनवच्छिन्ना च भवति घटभेदत्वावच्छिन्न स्वरूप संबंधावच्छिन्न प्रतियोगिता का अभावत्वावच्छिन्नैव साहितावच्छेद संबंध स्वरूप संबंध एव साहितावच्छेद अतिरिक्त संबंधावच्छिन्न प्रतियोगिता का अभावत्व अनवच्छिन्ना भवति साहितावच्छेद संबंधावच्छिन्न प्रतियोगिता का अभावत्व व्याप्याति भवति घटनिष्ठ प्रतियोगिता तादृश प्रतियोगितावच्छेद संबंधः तादात्म्य सम्बन्धः तेन सम्बन्धेन लक्षणघटकस्य घटभेदाभावस्य घटत्वस्याधिकरणं घटत्वं तद्वृत्तित्वमेव घटत्वत्वे वर्तते वृत्तित्वाभावो नास्ति च व्याप्तिः अतः अत्यन्ताभावत्रूपानियुक्तानिरूपत्वं विषयणं दत्तम् एवञ्च एतादृशकल्पानुसरणे पूर्वोक्तस्थलद्वये व्याप्तिः परिह्रियते मूले अव्याप्तिः लगति घटभिन्नं घटत्वत्वाच्चत्र तादृश अव्याप्तिपरिहारार्थम् अत्यन्ताभावत्रूप अनियुक्तानुरूपितत्वं साध्याभाववृत्ति साध्यामान्यां प्रतियोगितायां यन्निवेशितं तदपि अत्यन्तं सङ्गच्छते इति न कोऽपि ज्येष्ठः पदमानि साति